नमस्कारः। स्वागतं सर्वेषां संस्कृतसाहित्येतिहासे। प्रिय छात्राः, गतपाठे भवद्भिः वैदिकसाहित्यस्य इतिहासे पठितं वेदाः, वेदानां रचनाकालः, ब्राह्मण आरण्यकग्रन्थाः, उपनिषदः, वेदांगानि च, तेषां महत्त्वं, वर्ण्यविषयः इत्यादीनां विषये पठितम्। तत्र समासेन सर्वेषां विषये यथामति विवेचनं कृतं मया। तत्रैव अस्माभिः तदपि कथितमेव यत् संस्कृतसाहित्यं हि वैदिकं लौकिकम् इति द्विविधम् अस्ति। वैदिकसाहित्यस्य इतिहासं विज्ञाय अद्य वयं लौकिकसंस्कृतसाहित्यस्य इतिहासं पठिष्यामः। संस्कृतसाहित्ये यथा वैदिकसाहित्यस्य महत्त्वं वर्तते तथैव लौकिकसाहित्यस्यापि। लौकिकसाहित्येपि विविधं साहित्यं वर्तते। अस्मिन् भागे वयं रामायणम् आदिकाव्यं, महाभारतम्, अष्टादश पुराणानि च इति विषयम् अधिकृत्य चर्चां करिष्यामः। तत्र अद्यतनाः अस्माकं ये पठनीयाः विषयाः सन्ति ते अत्र लिख्यन्ते। आदिकाव्यं रामायणं, तद्रचनाकालश्च, महाभारतं, तद्रचनाकालः, पुराणानि, तेषां रचनाकालः, उपपुराणानि च। वयं सर्वेपि जानीमः यत् अखिलेपि जगति तले यत् प्रप्रथमं काव्यम् अस्ति तदेव रामायणं वाल्मीकिविरचितं, यद्धि आदिकाव्यनाम्ना अपि सुप्रथितम् एव। अद्य वयं सर्वप्रथमं विचारयामः आदिकाव्यं रामायणं। लौकिकसंस्कृतसाहित्ये रामायणात् प्राचीनः काव्यलक्षणयुक्तः कोऽपि ग्रन्थो न श्रूयते, नैव च दृश्यते। रामायणं हि वीरगाथामात्रं, शुष्क इतिहासमात्रं न, यतः तत्र प्रकृतेः अपि वर्णनं कृतमस्ति। एतस्मादेव कारणात् रामायणं काव्यम् इति कथ्यते। यतोहि काव्येषु न केवलं गाथाः उल्लिखिताः भवन्ति, नैव च केवलः इतिहासः भवति, तत्र तु प्राकृतिकसौन्दर्यस्यापि वर्णनं भवति। अपि च पर्यावरणादि आधुनिकविषयाणाम् अपि समावेशो भवति। रामायणस्य रचना यत् पात्रम् अधिकृत्य जाता, तस्य पात्रस्य भगवतः रामस्य अपि चरितं नूनम् अनुकरणीयम्। अद्यापि सर्वतः अपि आदर्शः सः। रामः एकः आदर्शः पुत्रः, आदर्शः भ्राता, आदर्शः शिष्यः इत्यादि रूपेण रामायणस्य 7 काण्डेषु वर्णितमस्ति। अद्यापि जनाः तस्य चरितस्य अनुकरणं कृत्वा आत्मनः जीवने सद्गुणान् आनयन्ति। इदानीं वयम् आदिकाव्यस्य रामायणस्य रचनाकालविषये पठामः। रामायणस्य रचनाकालः। रामायणम् आदिकाव्यं, वाल्मीकिश्च आदिकविः। यदा वयं संस्कृतभाषायाः इतिहासं चर्चयामः, संस्कृतभाषायाः इतिहासविषये वदामः, तदापि अयं प्रसङ्गः आयाति। मया तु सर्वत्र एव उच्यते, निखिलेपि जगति संसारेऽस्मिन् यदि वाल्मीकिः आदिकविः, रामायणं च आदिकाव्यं, तर्हि संस्कृतम् आदिमा भाषा। ततः पूर्वमपि वैदिकवाङ्मये अपि संस्कृतभाषायाः एव प्रयोगः।
प्रथमे भागे अस्माभिः पठितमेव यत् पूर्वम् अस्माकं धरातले सर्वेपि जनाः स्वकीयान् सर्वान् अपि व्यवहारान् संस्कृतभाषामाध्यमेन कुर्वन्ति स्म। अत्र कस्यापि विदुषः विप्रतिपत्तिर्न वर्तते, परन्तु रामायणस्य रचनाकालविषये मतैक्यं नास्ति विदुषां। केचन वाल्मीकिं रामसमकालीनं त्रेतायुगीनं मन्यन्ते, परं तत्र प्रमाणाभावः। यदि वाल्मीकिः त्रेतायुगस्य कविः चेत् तत्र कोऽपि तादृशः प्रमाणः स्यात्, किमपि तादृशं प्रमाणं भवतु, परन्तु प्रमाणाभावात् एतत् कथमपि मंतुं न शक्यते। महाभारते रामायणं पूर्ववर्ती इति वर्णितम् अस्ति। अनेन वयं वक्तुं शक्नुमः यत् महाभारतात् प्रागेव रामायणस्य रचना जाता इति। तत्र सः कथयति भगवान् वेदव्यासः, अपि चायं पुरा गीतः श्लोको वाल्मीकिना भुवि भुवि भूम्यां धरणीतले अयं वाल्मीकिना पुरा गीतः श्लोकः अस्ति इति एवं प्रकारेण तत्र उल्लेखः। अनेन प्रमाणेन स्पष्टं भवति यत् रामायणं महाभारतात् प्राक्तनं काव्यम् इति। महाभारतस्य कालः 5ं शताब्दपूर्वो मन्यते। तदनुसारं रामायणं ततः पूर्वं 6ठ शताब्दपूर्वस्य रचना इति स्पष्टम् एव भवति। तत्र अन्यानि अपि प्रमाणानि सन्ति। अत्र मया इतोपि प्रमाणद्वयं प्रदीयते। तेषु एकं प्रमाणं, रामायणे महाभारतस्य कस्यापि पात्रस्य नाम नोपलभ्यते, किन्तु महाभारते रामकथा वर्णिता, अतः रामायणम् एव प्राचीनम् इति स्वयमेव सिद्धम् अनेन प्रमाणेन। यत् काव्यं पूर्वं भवति तस्य एव काव्यस्य उद्धरणम् अन्य काव्यकर्ता कविः लेखकश्च दातुं शक्नोति। रामायणे कौशलराजधानी अयोध्या वर्णिता अस्ति, परं बौद्धैः यवनैः पतञ्जलिना च कौशलराजधानी साकेतः इत्युच्यते। अनेनापि स्पष्टम् एव भवति यत् रामायणं प्राचीनं। तत्र पद्यमिदं, कौशलो नाम मुदितः स्फीतो जनपदो महान् अयोध्या नाम नगरी तत्रासीत् लोकविश्रुता। लोकविश्रुता प्रसिद्धा अयोध्या नाम नगरी तत्र आसीत् इति अस्य भावः। अपि च रामायणे पाटलिपुत्रस्य, यदधुना भारतस्य बिहार प्रान्ते, तस्य बिहार प्रान्तस्य राजधानी पटना इति उच्यते, तस्य नाम नास्ति। यतोहि तस्य स्थापना बिम्बसार पुत्रेण अजातशत्रुणा ईसा पूर्वं 400 शतके कृता अस्ति। अनेनापि स्पष्टं भवति यद् रामायणं ततः पूर्वम् एव रचितम्, अर्थात् ईसायाः पूर्वं 400 वर्षाणि। तदा बिम्बसारस्य पुत्रः अजातशत्रुः पाटलिपुत्रस्य स्थापनां करोति, ततः 200 वर्षाणि पूर्वम् एव रामायणं रचितम्। यदि ततः पूर्वं रामायणं रचितं चेत् तत्र पाटलिपुत्रस्य वर्णनं कथं कर्तुं शक्यम् इति। अनन्तरं याकोबी वर्यस्य मतस्य उल्लेखः अपि अत्र अनिवार्यः इति मन्ये। याकोबी वर्योपि बौद्धकालात् पूर्वमेव रामायणस्य रचनाकालं स्वीकरोति। यतोहि यदा वयं संस्कृतसाहित्यस्य इतिहासस्य चर्चां कुर्मः तदा याकोबी महोदयस्य, लोकमान्य महोदयस्य, लोकमान्यतिलकस्य च मतानाम् उल्लेखः अनिवार्यः भवति। उपर्युक्तैः सर्वैः अपि प्रमाणैः रामायणम् ईसायाः पूर्वं 6ठ शताब्द्यां रचितम् इति स्पष्टं भवति। ईसायाः पूर्वं 6ठ शताब्द्याम् अर्थात् 600 वर्षाणि पूर्वं तु तदा इदानीं 16+200 वर्षाणि, तु अत्र 16+200 अर्थात् 250 अधिकवर्षाणां पुरातनं काव्यमिदम् आदिकाव्यं रामायणम्। अन्यभिः नामभिः अपि ज्ञायते।
तत्र चतुर्विंशतिसाहस्री संहिता इति पदेनापि अभिधीयते। यतोहि रामायणे 24,000 श्लोकाः सन्ति इति। एतस्मात् कारणात् अपि च 7 काण्डेषु विभक्तम् इदम् आदिकाव्यं। बालकाण्डम्, अयोध्याकाण्डम्, अरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम्, उत्तरकाण्डं चेति। एतेषां काण्डानां मया एकस्मिन् पद्ये संग्रहः कृतः अस्ति। तत्पद्यम् अत्र उद्धृतं। बालायोध्या तथारण्यं किष्किन्धा सुन्दरं ततः युद्धमुत्तरकाण्डं च सप्तैतानि क्रमेण हि। अत्र क्रमेण सर्वेषां काण्डानां नामानि प्रदत्तानि सन्ति। शोकः श्लोकत्वमागतः। एतस्य उल्लेखः तत्र ध्वनिसम्प्रदायस्य प्रसिद्धेन आचार्येण श्रीमता आनन्दवर्धनाचार्येण कृतः अस्ति। सः कथयति शोकः श्लोकत्वमागतः, अर्थात आदिकवेः वाल्मीकेः मनसि क्रौञ्चद्वन्द्ववियोगोत्थः। तत्र क्रौञ्चपक्षिणः युगलं, काममोहितं युगलं विलोक्य यदा कश्चन व्याधः आगत्य तयोरेकं हन्ति, तदृश्यं विलोक्य महर्षिः वाल्मीकिः भृशं खिन्नः भवति। तस्य हृदये शोकस्य उत्पत्तिर्भवति। तदा तस्य मनसि यः श्लोकः सर्वप्रथमम् आगतः सः लौकिकछन्दसः प्रथमः श्लोकः, ततः एव लौकिकछन्दसः आविर्भावः भवति इति अस्माकं संस्कृतवाङ्मये सर्वेपि ये लेखकाः सन्ति ते लिखितवन्तः मन्यन्ते च। तत्र किमस्ति? मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः यत् क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् इति। एवं प्रकारेण एतस्य श्लोकस्य वयं व्याख्यां न गच्छामः। एवं प्रकारेण रामायणस्य संक्षिप्तं विवरणं तत्र भवद्भिः ज्ञातम्। इदानीं वयं महाभारतस्य विषये चर्चां करिष्यामः। महाभारतविषये तत्र भवद्भिः पूर्वमपि पठितमेव, यतोहि भवतां पाठ्यक्रमे महाभारतस्य एकं पर्व स्थापितमेव अस्ति, शान्तिपर्व। शान्तिपर्वणः अपि 92+100तमः अध्यायः। तस्य ये पाठाः सन्ति तेपि मया एव पाठिताः। अतः एतस्य विषये अधिकज्ञानाय तत्र ते पाठाः पुनः अवलोकनीयाः। महाभारतस्य प्राचीनं नाम जयः, तदनन्तरं भारतम्, अनन्तरं च महाभारतम् इति एवं प्रकारेण वर्णनम् उपलभ्यते। तत्र महाभारतस्य मङ्गलाचरणे अपि ततो जयमुदीरयेत् एवं प्रकारेण उल्लेखः आयाति। तस्य वर्णनं मया पूर्वं कृतमेव अस्ति। भारतं पञ्चमो वेदः। अस्माकं वैदिकसाहित्ये अस्माभिः येषां चतुर्णां वेदानां वर्णनं कृतं भवन्तः ज्ञातवन्तः। महाभारतम् अपि वेदतुल्यं तत्तुल्यम् अस्ति इति कारणतः अस्माकं ये आचार्याः सन्ति आसन् ते पञ्चमं वेद इति उक्तवन्तः। साम्प्रतिकाः केचन ये आचार्याः सन्ति, विद्वांसः, विचारकाः, शिक्षाशास्त्रिणः, मनीषिणः, ते महाभारतम् आचारशास्त्रं वदन्ति। नीतिशास्त्रं, धर्म अर्थ काम मोक्षाख्य चतुर्वर्ग साधनम् इत्यपि कथयन्ति केचन। किन्तु प्राचीनाः महाभारतस्य कृते इतिहासः, महाभारतम् अर्थात् भारतस्य इतिहासस्य प्रमुखः ग्रन्थः इति वदन्ति स्म। अनन्तरं केचन पुराणं मन्यन्ते। अपि च इतरे केचन विद्वांसः आख्यानकम् इति महाभारतस्य कृते वदन्ति स्म। वैष्णवसिद्धान्तप्रतिपादकोऽयं ग्रन्थः महाभारतनाम्ना निखिलेपि विश्वस्मिन् विश्वे प्रसिद्धः अस्ति। अतः केचित् वैष्णवस्मृतिः इत्यपि वदन्ति महाभारतम्। एवं प्रकारेण महाभारतविषये अस्माभिः इदानीं ज्ञातं। महाभारते 18 पर्वाणि सन्ति। तेषु आदिपर्व, सभापर्व,
वन पर्व, विराट पर्व, उद्योग पर्व, भीष्म पर्व, द्रोण पर्व, कर्ण पर्व, शल्य पर्व, सौप्तिक, स्त्री शांति पर्व, अनुशासन पर्व, अश्वमेध पर्व, आश्रमवासी पर्व, मौसल पर्व, महाप्रस्थानिक पर्व, स्वर्गारोहण पर्वादीनि 18 पर्वाणि। तत्र भीष्मपर्वणः विषये वयं सर्वेपि जानीमः एव। भीष्मपर्वणः एव कश्चन विशिष्टः भागः गीता, श्रीमद्भगवद्गीता या अस्माकं पूज्य भगवता विष्णुना उद्गीता, समाख्याता, व्याख्याता च। तस्याः विषये विश्वस्मिन् सर्वेपि जनाः विजानन्ति, किन्तु भीष्मपर्वणः भागः गीता अस्ति इति केचन एव जानन्ति। अतः तत्र भवद्भिः एतस्यापि प्रचारो विधेयः यद् गीता किमपि विशिष्टं पुस्तकं नास्ति, पृथक् पुस्तकं नास्ति, प्रत्युत महाभारतस्य भीष्मपर्वणः एव कश्चन भागः अस्ति इति। तत्र यदा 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 हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। एवं प्रकारेण श्लोक संख्या 1,00,000 वर्तते महाभारते इति सर्वविदितं तथ्यमिदं। अतएव महाभारतस्य अपरं नाम शतसाहस्री संहिता इत्यपि वर्तते। यतोहि शतवारं सहस्रं योजयामश्चेत् 1,00,000 भवति। महाभारतस्य विषये एका इतोपि सूक्तिः, एकम् इतोपि कथानकं वर्तते, बहु प्रसिद्धं। तदस्ति यन्न भारते तन्न भारते। अर्थात यत् महाभारत नामके ग्रंथे नास्ति, यस्य उल्लेखः, यस्याः विद्यायाः, यस्य विषयस्य वर्णनं महाभारत ग्रंथे नास्ति, तत् भारते देशे कुत्रापि नास्ति इति। अर्थात महाभारते सर्वमपि वर्णितं तत्र भगवता वेदव्यासेन इति कथनस्य अभिप्रायः। अपि च धर्मे अर्थे च कामे च मोक्षे च भरतर्षभ यदि हास्ति तदन्यत्र यन्नेहास्ति न तत् क्वचित् आदिपर्वणि स्वयमेव लिखति वेदव्यासः। धर्मार्थ काम मोक्षाः इति चत्वारः पुरुषार्थाः, तेषां सर्वेषाम् अपि वर्णनं तत्र महाभारते वर्तते। अतएव उच्यते यदि हास्ति तदन्यत्र, यस्य वर्णनं महाभारतकारेण कृतं तस्यैव वर्णनम् अन्ये कृतवन्तः। यस्य वर्णनं महाभारते नास्ति तस्य वर्णनं कुत्रापि नास्ति इति कथनस्य अभिप्रायः। महाभारतस्य रचनाकाल विषये यद्यपि बहु स्पष्टता नास्ति, परंतु तथापि ख्रीष्टपूर्व 5म शतक प्रणीते आश्वलायन गृह्य सूत्रे महाभारतस्य उल्लेखः प्राप्यते। अनेन वयम् इदं वक्तुं शक्नुमः यत् महाभारतम् अपि आश्वलायन गृह्य सूत्र समकालम् एव अस्ति, समकालिकम्। ईसायाः पूर्वं 400 वर्षाणि निर्मिते बौधायन सूत्रे अपि महाभारतस्य उल्लेखः अस्ति इति तत्र संस्कृत वाङ्मयस्य इतिहास ग्रन्थेषु उल्लिखितम् अस्ति। शान्तिपर्वणि दशावतार गणना काले बुद्धस्य नाम नास्ति। एवमपि वक्तुं शक्यते उपर्युक्तैः प्रमाणैः यत् महाभारतस्य रचनाकालः ईसायाः 500 वर्षाणि पूर्वमेव सिद्धः भवति इति। एवं प्रकारेण महाभारत विषये भवन्तः ज्ञातवन्तः। इदानीं रामायणस्य अनन्तरं महाभारतं, महाभारतस्य अनन्तरं पुराणानां क्रमः आयाति। पुराणानां विषये वयम् इदानीं पठामः। वेदविहितधर्माणां सरलसुबोधभाषायां वर्णनात् एव धार्मिकदृष्ट्या पुराणानां महत्त्वम् अधिकम्। तत्र उल्लिखितम् इतिहास पुराणाभ्यां वेदं समुपब्रह्मयेत् बिभेत्यल्पश्रुताद्वेदो मामयं प्रहरिष्यति। इतिहासः पुराणम्। अस्माकं संस्कृत विश्वविद्यालयेषु पुराणेतिहास नाम्ना आचार्य स्तरे
पाठ्यक्रमोऽपि सञ्चाल्यते एतस्मात् कारणादेव तत्र प्रसिद्धानां केषाञ्चित् पुराणानाम् अध्ययनं भवति। छात्राः पुराणविषये जानन्ति। प्राचीनभारतस्य इतिहासः पुराणेषु सुरक्षितः वर्तते। पुराणानाम् अध्ययनेन ज्ञायते के राजानः कीदृशाः राजानः कस्मिन् काले बभूवुः इति। पुराणानि न केवलं राज्ञां चरितं वर्णयन्ति, प्रत्युत ऋषीणाम् अपि चरितं वर्णयन्ति पुराणानि। अतएव पुराणानां महत्त्वम् इतिहासस्य अपेक्षया अधिकं भवति। अत्र पुराणस्य लक्षणविषये अपि विचारः कृतः अस्ति। पुरातनम् आख्यानम् उच्यते पुराणम्, अर्थात् पुरातनं किमपि कथानकम् आख्यानकं वा यत् भवति तदेव पुराणम्। पुराणं पुराणस्य एकः अर्थः प्राचीनम् इत्यपि भवति। पुराणमित्येव न साधु सर्वम् इत्यपि वदन्ति कवयः। इतिहासे केवला भूताः विषयाः एव वर्ण्यन्ते, परञ्च पुराणेषु भूताः वर्तमानाः भाविनश्च विषयाः वर्ण्यन्ते। अतएव पुराणानां महत्त्वम् अधिकम्। पुराणस्य लक्षणं सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पंचलक्षणम्। तस्य सामान्यरूपेण अर्थः अधः प्रदत्तः अस्ति। सर्गः अर्थात् सृष्टिः। सृष्टौ किं किम् अस्ति, किं किं जातं, तस्य वर्णनं पुराणेषु भवति। प्रतिसर्गः, प्रतिसर्गः अर्थात् लयः। कस्य लयः? सृष्टेः लयः। सृष्टेः लयानन्तरं पुनः सृष्टिः, प्रतिसर्गः इति। वंशः, वंशः अर्थात् सृष्ट्यादौ सृष्टेः आरम्भकाले या वंशावली प्रचलिता आसीत् तस्याः वंशावल्याः अपि वर्णनं पुराणेषु सम्प्राप्यते। अपि च मन्वन्तराणि, मन्वन्तराणि अर्थात् के मनवः कदा कदा पृथिव्यां जाताः इति। मनु अन्तरं, मनोः अन्तरम् इति मन्वन्तरं, तस्यैव बहुवचनस्य रूपं भवति मन्वन्तराणि। अनन्तरम् अग्रे अस्ति वंशानुचरितम्, अर्थात् सूर्यचन्द्रवंशयोः विशिष्य वर्णनं पुराणेषु कृतमस्ति। अन्येषाम् अपि वंशानां वर्णनं, कारणं यस्मिन् काले यस्य वंशस्य राजानः भवन्ति तस्य एव वर्णनं पुस्तकेषु क्रियते। कवयः यत्किमपि स्व उभयतः आत्मनः आत्मानं परितः सर्वतश्च पश्यन्ति, तस्य वर्णनं कुर्वन्ति। तो सूर्यचन्द्रवर्णयोः विशिष्य वर्णनम् इदं पंचकं पंचलक्षणम्। एतानि पंचलक्षणानि च न्यूनातिन्यूनं पुराणेषु अपेक्षन्ते इति। पुराणानां रचनाकालः, तत्र वेदेषु उपनिषत्सु च पुराणानां पुराणशब्दस्य वा इति वक्तुं शक्यते प्रयोगः जातः अस्ति। सर्वप्रथमम् अथर्ववेदे पुराणशब्दस्य प्रयोगो दृश्यते। ऋचः सामानि छन्दांसि पुराणं यजुषा सह इति अथर्ववेदे। तदनन्तरम् इतिहासः पुराणं विद्या उपनिषदः इति बृहदारण्यकोपनिषदि मिलति। एवमेव महाभारते अपि केषाञ्चन उपाख्यानानां वर्णनं समुपलभ्यते। महाभारते पुराणस्य उपाख्यानानां वर्णनम्। अत्र पुराणेषु कलियुगस्य राज्ञां वर्णनं दृश्यते। यथा विष्णुपुराणे मौर्य साम्राज्यस्य वर्णनं प्रथमायाति। मत्स्यपुराणे च आन्ध्रनृपतयः स्मृताः सन्ति। अपि तु वायुपुराणे च गुप्तवंशस्य राज्ञां वर्णनं दृग्गोचरी भवति। वायुपुराणे, मत्स्यपुराणे एवं प्रकारेण अग्निपुराणेपि भिन्न भिन्न तत्र राज्ञां वर्णनं सम्प्राप्यते। तदानीन्तन पर्यावरण संरक्षण चिंता अपि आचार्याणां ऋषीणाम् उद्धृता अस्ति पुराणेषु। यथा अधुना वृक्षारोपणस्य बहु प्रचारः क्रियते, तो तदर्थं पुराणानाम् अपि एकं विश्वविश्रुतं पद्यं प्रासंगिकम् इत्यहं मन्ये। यथा दशकूप समावापि दशवापी समो हृदः
दश हृद समः पुत्रः दश पुत्र समो द्रुमः। एवं प्रकारेण वृक्षाणां महत्त्वं पुराणेषु वर्णितमस्ति। गुप्तवंशस्य एव राजा हर्षः, यस्य कालः षड्शतवर्षात् 47+800 ईस्वीयवर्षमस्ति, तस्य अपि तत्र वर्णनं प्राप्यते एव, यथा मया पूर्वम् उक्तम्। एवं वाणभट्टेनापि कादम्बर्यां वायुपुराणस्य निर्देशः कृतः अस्ति। निष्कर्षतः वयं पुराणानां रचनाकालविषये वक्तुं शक्नुमः यत् पुराणानां रचना 5वीं शताब्दीतः 7वीं शताब्द्योर्मध्ये जाता अस्ति इति। अत्र किमपि प्रमाणं नास्ति यत् 5वीं शताब्दीतः 7वीं शताब्द्योर्मध्ये सर्वेषां पुराणानां तत्र क्रमशः कस्य कस्य पुराणस्य कदा कदा रचना जाता। अत्र यतोहि 4 एव भागेषु समग्रस्यापि संस्कृतसाहित्येतिहासस्य पाठः करणीयः इति कृत्वा साररूपेण एव मया अत्र वर्णनं क्रियते छात्राणां सौकर्याय। तु अतः विस्तृतज्ञानाय अस्माभिः अन्यानि पुस्तकानि अपि पठनीयानि। पुराणानां संख्या यद्यपि सर्वसिद्धा एव अस्ति, सर्वे जानन्ति एव 18 पुराणानि। यथा उक्तम् 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनं। निर्विवादं खलु पुराणानाम् 18त्वं, तत्र न कोऽपि विवादः। तेषां नामानि स्मर्तुम् इदम् अधोलिखितं पद्यं बहु उपकारकम् इत्यहं मन्ये। अत एव मया इदं पद्यम् अत्र उद्धृतम् अस्ति। म-द्वयं भ-द्वयं चैव ब्र-त्रयं व-चतुष्टयम् अनापलिङ्गकूस्कानि पुराणानि प्रचक्षते। एवं प्रकारेण एतस्य श्लोकस्य रटनेन 18 पुराणानां नामानि सरलतया सहजतया अनायासेन एव स्मर्यन्ते। म-द्वयम् अर्थात् मत्स्य मार्कण्डेय नामके 2 पुराणे, भ-द्वयम् इत्युक्ते भविष्य भागवत पुराणे, ब्र-त्रयम् अर्थात् ब्रह्मांड पुराणं, ब्रह्मपुराणं, ब्रह्मवैवर्त पुराणं च इति। व-चतुष्टयम् अर्थात् वामन पुराणं, वराह पुराणं, विष्णु पुराणं, वायु पुराणम् इति। एवं प्रकारेण एतानि 7, 8, 9, 10, 11 पुराणानि संजातानि। इदानीं 7 पुराणानि अवशिष्टानि। तानि कानि? तानि कानि इति जिज्ञासायाम् अ अर्थात् अग्निपुराणं, न अर्थात् नारदपुराणं, प अर्थात् पद्मपुराणं, लिङ् अर्थात् लिङ्गपुराणं, ग अर्थात् गरुडपुराणं, कु अर्थात् कूर्मपुराणं, स्कानि इत्युक्ते स्कन्दपुराणम् इति। एवं प्रकारेण 18 पुराणानां नामानि वयं सरलतया स्मर्तुं शक्नुमः। यदा कदापि कश्चित् जनः अस्मान् संस्कृतज्ञः, धवलवेशधारी, धौतवस्त्रधारी, शास्त्री इति दृष्ट्वा पृच्छति कति पुराणानि, कति वेदाः, कति उपपुराणानि, काश्च उपनिषदः। तो अतः अस्माभिः सर्वैः अपि एतद् ज्ञातव्यमेव। पुराणेषु श्लोकसङ्ख्या यद्यपि अत्र सङ्ख्यासु भेदो भवितुमर्हति, किन्तु तथापि मया येषां पुस्तकानां पाठनिर्माणकाले अध्ययनं कृतं, तत्र मया यत्किमपि प्राप्तं ततः आनीतमस्ति। नवनीतरूपं सारभूतं तत्त्वं तन्मत्स्यमिति जानीध्वं सहस्राणि 14 अर्थात् 14,000 श्लोकाः मत्स्यपुराणे। पुराणं 9,000 मार्कण्डेयमिहोच्यते। मार्कण्डेयपुराणे 9,000 श्लोकाः, 18,000 तद् भागवतमुच्यते। भागवतपुराणे 18,000 श्लोकाः सन्ति। 24,000 तथा 500 च भविष्यचरितप्रायं भविष्यं तदिहोच्यते। 24,000 500मितानि श्लोकानि तत्र पद्यानि। अत्र 500 इत्यस्य उल्लेखः न जातः, तत्र तद् यथा उच्यते तथा भवन्तः गृह्णन्तु इति निवेदनं। ब्रह्मं 13,000 पुराणं परिकीर्त्यते। ब्रह्मपुराणे 13,000 पद्यानि, तदष्टादशसहस्रं ब्रह्मवैवर्तमुच्यते। ब्रह्मवैवर्तपुराणे 18,000 श्लोकाः। एवं
तच्च 12,000 ब्रह्मांडम द्विशताधिकम 12,000 श्लोकाः ब्रह्मांड पुराणे, वामन पुराणे 10,000 श्लोकाः, 24,000 तद् वराहमिहोच्यते, वराह पुराणे 24,000 श्लोकाः, आग्नेयं च तत् 16,000 16,000 संख्याकाः श्लोकाः, आग्नेय पुराणे 24,000 वायवीयं निगद्यते, वायवीय वायुपुराणे 24,000 संख्याकाः श्लोकाः सन्ति इति, 23,000 वैष्णवं विष्णुपुराणे 23,000 संख्याकाः श्लोकाः, एवं 25,000 नारद पुराणे 25,000 मिताः श्लोकाः, पद्मपुराणे 55,000 श्लोकाः, 11,000 श्लोकाः लिंगपुराणे, अपि च 18,000 पद्यानि गरुणपुराणे, 18,000 एव पुनः कूर्मपुराणे, अपि च अन्तिमे स्कंदपुराणे तु अत्र 1,000,000 अर्थात 81,100 श्लोकाः। स्कंदम नाम पुराणञ्च हेकाशीतिर्निगद्यते सहस्राणि शतञ्चैकं बहुखंड समन्वितम्। स्कंद पुराणस्य तत्र केदारखण्डः, मानसखण्डः, नेपालखण्डः, पाञ्चालखण्डः एवं प्रकारेण विभिन्न खण्डाः सन्ति, तत्र काशीखण्डः एवं प्रकारेण एतेषां पुराणानाम् अत्र वर्णनं जातम्। आहत्य मया योजनं कृतमस्ति तत्र पुराणेषु कति पद्यानि कति श्लोकाः सन्ति, तर्हि आहत्य 8,13,000 श्लोकाः भवन्ति, अर्थात 4,13,000 इति पद्यानि। संख्यायाम् अस्यां भेदो भवितुमर्हति, यथा मया पूर्वमेव उक्तमासीत् तत्र, किन्तु सामान्यतः इयं संख्या बहुषु पुस्तकेषु दृश्यते। प्रायेण सर्वेषु पुराणेषु अनुष्टुप्वृत्तस्य श्लोकाः दृश्यन्ते, परन्तु क्वचित् अन्येषाम् अपि छन्दसां प्रयोगः कृतः अस्ति तत्र वेदव्यासेन। एवं प्रकारेण उपपुराणानि, उपर्युक्त 18 पुराणानि अतिरिच्य 18 एव उपपुराणानि अपि सन्ति। तेषां नामानि तत्र भवन्तः पश्यन्ति। सनत्कुमार, नारसिंह, स्कांद, शिवधर्म, आश्चर्य, नारदीय, कापिल, वामन, औशनस, ब्रह्मांड, वरुण, कालिका, माहेश्वर, सांब, सौर, पाराशर, मारीच, भार्गवेति। अत्र नामभेदोपि भवितुं शक्यते। तत्र अवधेयम् इदं यद् देवी भागवते तु स्कंद, वामन, ब्रह्मांड, मारीच, भार्गवेति पुराण पंचकस्य स्थाने शिव, वामन, आदित्य, भागवत, वासिष्ठ इति नाम पंचकं वर्णितम् अस्ति। एतदनुसारं श्रीमद्भागवतम् उपपुराणम् इति स्पष्टं भवति। श्रीमद्भागवत पुराणस्य अधुना कथाः अनेके आचार्याः कुर्वन्ति। तत्र केचन तु समीचीनतया श्रीमद्भागवत पुराणस्य अध्ययनं विधाय कथां कुर्वन्ति, किन्तु अन्ये केचन तादृशाः अपि भवन्ति ये तत्र श्रीमद्भागवतस्य सम्यक् अध्ययनं विना एव कथां कर्तुं यतन्ते। यतोहि श्रीमद्भागवतं तु बहु विशालं कठिनं च शास्त्रं। तस्य विषये उल्लिखितमस्ति विद्यावतां भागवते परीक्षा, अतः विद्वद्भिः इदमपि अवधेयमेव। इत्थम् उपर्युक्तवर्णनेन इदं लौकिकसंस्कृतसाहित्यस्य रत्नभूतानां पुराणानां, रामायणस्य, पंचमवेदस्य, महाभारतस्य च विषये भवन्तः ज्ञातवन्तः। अनेन ज्ञानेन नूनम् एव तत्र भवतां या जिज्ञासा सा शान्ता स्यात्। पुराणानां विषये, रामायणस्य च विषये, महाभारतस्य च विषये तत्र किं किम् अस्ति इति सामान्येन भवन्तः विज्ञाय नूनम् एव उपकृताः भवेयुः इति मे दृढीयान् विश्वासः। अस्मिन् भागे एतावदेव उक्त्वा अहं स्वकीयां वाचं विरमयामि।
अग्रिमे अन्तिमे च भागे वयं महाकाव्यानां खण्डकाव्यादीनां च इतिहासं ज्ञास्यामः। भवेत् तावत् शुभं मङ्गलम्।